श्री भैरव सहस्त्रनाम स्तोत्रम। ओम भैरवाय नमः। ओम ह्रीं बटुकः कामदो नाथो अनाथ प्रिय प्रभाकरः भैरवो भीतिहादर्पः कंदर्पो मीनकेतनः हडो बटुक भूतेशो भूतनाथः प्रजापतिः दयाल क्रूर ईशानो जनीशो लोकवल्लभः देवो दैत्येश्वरो वीरो वीरबन्धो दिवाकर बलिप्रियः सुरश्रेष्ठः कनिष्ठो नैष्ठिकः शिशुः महाबली महातेजा वित्तजो द्युतिवर्धनः तेजस्वी वीर्यवान् वृद्धे विवृद्धे भूतनायकः बालकः पालकः कामो विकामः काममर्दनः कालिका रमणः काली नायकः कालिका प्रिय कालीशः कालिशकान्तः कालिकानन्दवर्धनः कालिका हृदयज्ञानी कालिकानत नमो नमः खगेशः खेचरः खेटो विशिष्टो खेटकप्रियः कुमारः क्रोधिनः काली प्रियः पर्वतरक्षकः गणेज्यो गणयो गूढो गूढप्रायो गणेश्वरः गणनाथो गणश्रेष्ठो गणमुख्या गणप्रियः घोरनादो घनश्यामो घनस्वामी घनान्तकः चम्पकाभिश्चिरञ्जीवो चारुवेशश्चराचरः चिन्त्यो अचिन्त्य गुणो धीमान् सुचित्तस्थिश्चित्तीश्वरः छत्री छत्रपतिश्छत्ता छिन्ननासा मनः प्रियः छिन्नभश्छिन्न सन्तायश्छद्दिशच्छर्दिनान्तकः जेतासिष्णुर्जहीशानो जनानन्दो जनेश्वरः जनको जनसन्तोषो जय जाप विनाशनः सासन्धरो जनाराध्यो जनाध्यक्षो जनप्रियः जीवहा जीवदो जन्तुर्जीवनाथो जलेश्वरः जयदो पित्वरो जिह्वो जय श्री जयवर्धनम् जय भूमिर्जयकारी जय हेतुर्जयेश्वरः अङ्कारकृतनन्तात्मा झङ्कार हेतुरात्मभूः झन्योश्चरी हरिभर्ता विभर्ता भृत्यकेश्वरः सीत्कार हृदयेयात्मा टङ्केशोऽठङ्कनायकः ठकार भूठरध्रीशो गिरिपृष्ठकरः पतिः ढुण्ढिर्ढक्वका प्रियः पान्थो ढुण्ढिराजो निरन्तकः ताम्रस्तीमरश्वस्तोता तीर्थराजस्तडित्प्रभः त्र्यक्षस्त्र्यक्षकस्तम्भ स्ताक्षकस्तम्भटेश्वरः स्थालस्थः स्थावर स्थाता स्थिरबुद्धिः स्थिरेन्द्रियः स्थिरज्ञानी स्थिरप्रीतिः स्थिरस्थितिः स्थिराशपः दामो दामोदरी दम्भो दडिमी कुसुमप्रिय दारिद्र्यहादमि दिव्यो दिव्यदेहो दिनप्रभः दिनकरो दिवानाथो दिवशेषो दिवाकरः
दीर्घश्रवरो दलज्योतिर्दलेशीदलसुन्दरः दलप्रियो दलाभासो दलपूज्यो दलप्रभुः दलकान्तिर्दलाकारो दलसेको दलार्चितः दीर्घबाहुदलश्रेष्ठो दललुब्धो दलाकृतिः दानवश्यो दयासिन्धुर्दयालुदर्शिवल्लभः धनेशो धनदो धर्मो धनराजो धनप्रभुः धनप्रदो धनाध्यक्षो धनमान्यो धनञ्जय धीधरो धातुको धाता ध्रुवो धूमलवर्धनः धनिष्ठा ध्रुवलच्छभिधनकाम्यो धनेश्वरः धीरो धरतरो धेनुर्धीरशो धरणीप्रभुः धराधीशो धरानाथो धरणीनायको धरः धराकान्तो धरापालो धरणीजनवल्लभः धराधरो धरो धृष्टो धृतराष्ट्रो धनीश्वरः नारदो नीरदो नेता नीतिपूज्यो नीतिप्रियः नीतिलभ्योन्नतिष्मनी नीतिलब्धो व्रतीश्वरः पार्थिवः पार्थसम्पूव्यः पार्थदः प्रणतः प्रथुः पृथिवीशः प्रथासूनः पृथिवीभत्य ईश्वरः पुराणः पारदः पान्थः पाञ्चलीपावकः प्रभुः पूर्वः सुरपतिशेयान् प्रीतिदः प्रीतिवर्धनः पार्वतीशः परेशानः पार्वतीं हृदयः प्रियः पार्वतीशः परेशानः पार्वतीं हृदयप्रियः पार्वतीरमणः पूतः पवित्रः पापनाशनः पात्रीपत्रालिसन्तुष्टः परितुष्टः पुमान् प्रियः पर्वेशः पर्वताधीशः पर्वतो नायकात्मजः फाल्गुनस्तु भणनाथः फणीशः फणरक्षकः फणीयतिः फणीशानः फणराजः फणाकृतिः बलिभद्रो बलिबालो बलधीर्बलवर्धनः बलप्राणो बलाधीशा बलिदानप्रियङ्करः बलिराणे बलिप्राणे बलिनाथो बलिप्रियः बलौवरश्च बालेशो बालकः प्रियदर्शनः भद्रो भद्रपदो भीमो भमसेनो भयङ्करः भवानीशो भवेशानो भवानीनायको भकः नकारो माधवो मीनो मीनकेतुर्महेश्वरः महेशुमर्दनो मन्थो मिथुनेशो अमराधिपः मरीचिर्मञ्जुलो मोहो मोहः मोहमर्दनः मोहको मोहनो मेधा प्रियो मोहविनायकः महीपतिर्महीशानो महीराजो मनोहरः महीश्वरो महीपालो महीनाथो महीप्रियः महीधरो महादेवो मनोराजो मनुप्रियः
मौनी मौनधरो मुइघो मन्दारो मतिवर्धनः मतिदो मन्थरो मन्त्रो मन्त्रीशो मन्त्रनायकः मेधावी मानदो मानो मानहा मानमर्दनः मीनगो मकराधीशो मधुरो मणिरञ्जितः मणिरभ्यो मणिभ्राता मणिमण्डनमण्डितः मन्त्रयो मन्त्रदो मुग्धो मोक्षदो मोक्षवल्लभः मल्लो मल्लप्रियो मञ्चो मल्लको मेलनप्रभुः मल्लिको मल्लिकागन्धी मल्लिकाकुसुमप्रियः मालतीशो मघानाथो अमोघमूर्तिधीश्वरः मूलाभो मूलहामूलो मूलदो मूलमत्सरः माणिक्यरुचिः सम्मुग्धे मणिकूटो मणिप्रियः मुकुन्दो मदनो मन्दो मन्दवन्द्यो मनुप्रभुः मनस्थो मेनकाधीशो मेनकाप्रियदर्शनः यामो यामो यमी देवो यादवो यदुनायकः याचकी याज्ञिको यज्ञो यज्ञेशो यज्ञवर्धनः रमापति रमाधीशे रमेशो रमवल्लभः रमापति रमानाथो रमाकान्तो रमेश्वरः रेवती रमणो रामो रमेशो रामनन्दनः रमामूर्तिरतीशानो राकायानायको रविः लक्ष्मीधरो ललज्जिह्वो लक्ष्मीबीजजपेरतः लम्पटो लंवराजेशो लम्बोदरो लकारभुः वामनो वल्लभो वन्द्यो वनमाली वनेश्वरः वनस्थो वनगोविन्द्यो विन्ध्यराजो वनव्ययः वनेचरो वनाधीशो वनमालाविभूषणः वेणुप्रियो वनाकारो वनाराध्यो वनप्रभुः शम्भुशङ्करसन्तुष्टः शम्बरारिः शरासनः शबरीप्रणतः शालः शिलीमुखध्वनिप्रियः शकुलः शल्कः शीतः शीतरश्मिः सितांशुकः शीलदः शीकरः शीलः शीलशीली शनैश्चरः सिद्धसिद्धिकरः साध्यः सिद्धिभूः सिद्धिभावनः सिद्धान्तवल्लभः सिन्धुः सिन्धुतीरनिषेवितः सिन्धुपतिः सरोधीरः सरसीरुः लोचनः सरित्पतिः सरित्संस्थः सरः सिन्धुः सरोवरः सखः सीरपतिः सूतः सचेतः सत्पतिः सितः सिन्धुराजः सदा भूतः सदाशिव सतांपतिः सदीशः सदनः सूरिः सेव्यमानः सतीपतिः सूर्यः सूर्यपतिः सेव्यः सेवाप्रियः सनातनः सतीशः सरशीनाथः सतीराजः सतीश्वरः
सिद्धिराजः सती दुष्टः सचिवः सव्यवाहनः सतीनायकसन्तुष्टः सव्यसाची सुमन्तकः सच्चितः सर्वसन्तोषी सर्वारामः सुसिद्धिद सर्वाराध्यः सचिवाख्यः सतीपति सुसेवितः सागरः सगरः सार्थः समुद्रः समुद्रप्रियः समुद्रतीरः सन्तुष्टः समुद्रप्रियदर्शनः समुद्रीशः सरोनाथः सरसिजविलोचनः सरसीजलदाकारः सरसीजलदार्चितः समुद्रिकः समुद्रात्मा साध्यमानः सुरेश्वरः सुरसेव्यः सुरेशानः सुरनाथ सुरार्चितः सुराध्यक्षः सुराराध्यः सुरवन्द्यविशारदः सुरमुख्यः सुरप्रायः सुरसिन्धुनिवासवान् सुधाप्रियः सुधाधीशः सुधाराध्यः सुधापतिः सुधानाथः सुधाभूतः सुधासागरसेवितः हारको हीरको हन्ता कहिष्य रुचिः प्रभु हव्यवाही हरिद्राभो हरिद्वारसमर्दनः हेतुर्हरित्राता हरिनाथो हतुर्हरिप्रियः हरिपूज्यो हरिप्राणे हरिरिष्टो हरीन्द्रकः हरीशो सन्तको हीरो हरिनामपरायणः हरिमुग्धो हरिभ्यो च हरदासो हरीश्वरा हरो हरिपतिर्हारो रोहिणी चित्तहारकः हरहितो हरप्राणो हरवाहनशोभनः हासो हासप्रियो हुतवाहना। इसे पुनः पढ़ें। हासो हास प्रियो हुतवाहनः हुताशनो हलिहक्को हलाहल हलायुधः हलाकारो हलीनाशो हलिज्यो च हलिप्रियः हरपुत्रो हरोत्साहो हरसूनुर्हरात्मजः हरवन्द्यो हराधीशो हरान्तको हराकृतिः हरमान्यो हराङ्कस्थो हरवैरिविनाशनः हरशत्रुर्हरावार्षो अहङ्कारो हरिणीप्रियः हाटकेशो हरेशानो हाटकप्रियदर्शनः हाटको हाटकप्राणो हाटकभूषणभूषितः हेतिको हन्तको हंसो हंसगतिर्हरभयः हंसीपतिर्हरोन्मतो हंसीशो हरवल्लभः हरयुष्पप्रभो हंसी प्रियो हंसविलासकः हरविजरतो हारी हुरितो हरिताम्पति हरित्प्रभुर्हरित्पालो हरिरन्तरनायकः हरिद्दिशो हरित्प्राणो हरिप्रियप्रियो हरिः
हेरम्बोऽहङ्कृतिक्रुद्धो हेरम्बानन्दनो हठी हेरम्बप्राणसंहर्ता हेरम्बहृदयप्रियः क्षमापतिक्षणक्षान्तः क्षुरद्धारक्षितीश्वरः क्षितीशः क्षितितः क्षीणः क्षितिपालः क्षितिप्रभुः क्षितिशानः क्षितिप्राणः क्षितिनायकसत्प्रियः क्षितिराजः क्षणाधीशः क्षणपतिः क्षणेश्वरः क्षणप्रियः क्षमानाथः क्षणदानायकः प्रियः क्षणिकः क्षणदाधीशः क्षणदाप्राणदः क्षत्री क्षमः क्षोणिपतिः क्षोभः क्षोभकारी क्षमाप्रियः क्षमाशीलः क्षमारूपः क्षमामण्डनमण्डितः क्षमानाथः क्षमाधारः क्षमाकारी क्षमाकरः क्षेमः क्षीणरजः क्षुद्रः क्षुद्रपानविशारदः क्षुद्रेशानः क्षमाकारः क्षीरपानकतत्परः क्षीरक्षायी क्षणेशानः क्षोणिभृत्क्षणदोत्सवः क्षेमङ्करः क्षमालुब्धः क्षमाशास्त्रविशारदः क्षमीश्वरः क्षमाकामः क्षमाहृदयमण्डन नालाद्रिसचराशीषो पुनः पढ़ें नालाद्रिसचराशीषे नीलपर्वतसन्निभः नीलमणिप्रभारम्य शशिभूषणभूषितः शशधरः शरीभूतो मुण्डमालाविभूषितः मुण्डस्थो मुण्डसन्तुष्टो मुण्डमालाधरो अनधः दिग्वासाविदिगाकरो दिगम्बरवरप्रदः दिगम्बरीश आनन्दो दिगम्बरतनुद्भवः पिङ्गलैकजटो घृष्टो डमरुवादनप्रियः श्रणीकरः श्रणीशानः खङ्घ्रसङ्गपालकः शूलहस्तो मतङ्गाभो मातङ्गोत्सवसुन्दरः अभयङ्कर ऊर्ध्वगोलङ्कापतिविनाशनः नगाशायो नगेशो नो नागमण्डनमण्डितः नगाकोश नगाधीशो नागशायी नगप्रियः घटोत्सवो घटाकारो घण्टावाद्यविशारदः कपालपाणिरम्बेशः कपालासनसादनः पद्मपाणिकपालश्च त्रिनेत्रो नागवल्लभः किङ्किणीजालसन्तुष्टो जलप्रायो जलाकरः अपमृत्युहरो माया मोहमूलविनाशनः आयुर्धः कमलानाथः कमलाकान्तवल्लभः राज्यदो राजराजेशी राजीवपट्टशोभनः डाकिनीनायको नित्यो नित्यधर्मपरायणः डाकिनी हृदयज्ञानी डाकिनी देहनाशकः डाकिनी प्राणदः शुद्धः शुद्धेयचरितो विभुः हेम
प्रभो हिमेशानो हिमानी प्रियदर्शनः हेमदूमर्मदूनामी नामधेयो नमात्मजः वैकुण्ठो वासुकी प्राणो वासुकी कण्ठभूषणः कुण्डलीशो मखध्वंसी मखराजो मरदेश्वरः मखाकारो मखाधीशो मखमालाविभूषणः अम्बिकावल्लभो वाणी पतिर्वर्णी विशारदः वाणी गुह्वाच प्राणश्च वचस्थो वचनप्रियः वेसाधरो दिशामीशो दिग्नागेहि दिगीश्वरः दूर्वा प्रियो दुराराध्यो दारिद्र्यभयगञ्जनः तर्कस्तर्कप्रियस्तर्क्यो वितर्कस्तर्कवल्लभः तर्कसिद्धोऽतिसिद्धात्मा सिद्धदेहो गुहाशयः ग्रहगर्भो ग्रहेशानो गन्धगन्धी विशारदः मङ्गलो मङ्गलाकारो मङ्गलवाद्यवादकः मङ्गलीशो विमानस्थो विमानो नैकनायकः बुधेशो विबुधाधीशो बुधवरो बुधाकरः बुधनाथो बुधप्रीतो बुधपन्द्यो बुधाधियः बुधसिंहो बुधप्राणो बुधबुद्धो बुधप्रियः सोमपभो मनः सिद्धो मनोजप्राणनाशनः सोमेशो मशकाकारो सोमपः सोमनायकः कामगः कामहाबोधः कामनाफलदोणीयः त्रिदशो दशरात्रेषु दशाननविनाशनः लक्षणो लक्ष्यसम्भर्ता लक्ष्यसङ्ख्यो मनः प्रियः विभावसुर्नलेशानो नायको नगजाप्रियः नलकान्तिर्मलोत्साहो नरदेवो नराकृतिः नरपतिर्नरेशानो नारायण नरेश्वरः अमिलो मारुतो मांसो मांसैककरसेवितः मरीचिर्मरीशानो मागधो मगधप्रभु सुन्दरी सेवकोद्धारी द्वारदेशनिवासनः देवकी गर्भसञ्जातो देवकी सेवकः कुहुः बृहस्पति कविः शुक्रः शारदा साधकप्रियः शारदा साधकः प्राणः शारदा सेवकोत्सुकः शारदा साधकश्रेष्ठो वीतरागो गजप्रभुः मांसप्रियो मधुप्राणो मधुमांसमहोत्सवः मधुपो मधुपश्रेष्ठो मधुपानसदारतिः मोदकादानसम्प्रीतो मोदकामोदमोदितः आमोदो मोदिते नन्दी नन्दकेशो नन्देश्वरः नदीप्रियो नदीनाथो नदीतीररुहस्तपः तपनस्तापनताम्रतापहातापकारकः पतंगो गौमुखो गौरो गोपालो गोपवर्धनः
गोपतिर्गोपसंहर्ता गोवृन्दैकप्रियोतिगः गर्विष्ठो गुणरम्यश्च गुणसिन्धुर्गुणप्रियः गुणपूज्यो गुणायेतो गुणवाद्यो गुणोत्सुकः गुणीशः केवलो गभः सुगर्भो गर्भरक्षकः गाम्भीर्यधारको धर्ता विधर्ता धर्मपालकः जगदीशो जगन्मित्रो जगत्त्राता जगत्प्रभुः जगद्धाता जगद्भोक्ता जगज्जाप्यविनाशनः जगत्कर्ता जगद्धर्ता जगज्जीवनः जीवनः मालती पुष्पसप्रीतो मालती कुसुमप्रभुः मालती कुसुमाकारो मालती कुसुमोत्सवः रसालमञ्जरी लुब्धो रसालनिषेवितः रसालमञ्जरीरम्यो रसगन्धतरुवल्लभः रसालतरुवासी वै रसालफलसुन्दरः रसालरससन्तुष्टो रसालरसलालसः केतकी दुष्टसन्तुष्टो केतकी गर्भसम्भवः केतकी पत्रसङ्काशः केतकी प्राणनाशनः गर्तस्थो गर्तगम्भीरो गर्तेशो गर्तनातकः गर्तगेशोऽतिगर्तस्थो गर्तक्षीरनिवासकः गणसेव्यो गणाध्यक्षो गणराजो गणावयः आनन्दभैरवो भीरु भैरिवेशो सरुर्भगः सुब्रह्मभैरवो वाम भैरवो भूतभावनः भैरवीतनयो देवी पुत्रः पर्वतसम्भवः नाम्ना येतसहस्रेण स्तुत्वा बटुकभैरवम्। ये 1000 नाम श्री बटुक भैरव जी के हैं, सहस्त्र नाम है उनका, और ये रुद्रामल तंत्र से हमने लिया है और बड़ा ही प्रभावशाली ये स्तोत्र है। ये बहुत सरलता से उपलब्ध है इंटरनेट पर, आप इसको देखें, पढ़ें, इसका नित्य पाठ किया करें, इसका नित्य श्रवण किया करें, सुना करें, पढ़ा करें, इस पर मनन किया करें, इस पर विचार किया करें। यदि इसके 1-2 श्लोक भी नित्य प्रति पढ़ लिया करें तो बटुक भैरव नाथ की कृपा आप पर होगी। इसका बड़ा विचित्र फल बताया गया है। इसके पाठ का और उसके सुनने का जो फल बताया गया है रुद्रामल तंत्र में वो बड़ा विशिष्ट है। कारण कि उससे आपको इस संसार में रहने में कोई भी असुविधा नहीं होती है, यानी ये आपके अधिकांश कार्यों को सफल बनाने में आपकी सहायता करता है। इस स्तोत्र से निकली हुई ऊर्जा आपके जीवन को परिवर्तित करने का कार्य करती है। कैसे? इसकी फलश्रुति के विषय में कहा गया है कि ये सभी, इसका पाठ, इसका श्रवण सभी अभीष्ट फलों को देने वाला है, अत्यंत प्रबल और रहस्यमय है। इसको तुरंत और उत्तम फल देने वाला बताया गया है। इसके पाठक को, इसके सुनने वाले को कभी कोई कष्ट नहीं होता। वो जीवन में ऐश्वर्य और उपलब्धियां तो प्राप्त करता ही है, अंत में शिवलोक में स्थान भी पाता है। इसका नियमित पाठ करने वाले से बीमारियां, महामारी दूर रहती हैं, भूत प्रेत ऊपरी बाधाएं दूर भागती हैं, सभी प्रकार के दोष, पातक और पापों से मुक्त रहता है। इसका जो पाठ करने वाला है, इसका जो श्रवण करने वाला है, उसको दैहिक, दैविक और भौतिक दुख नहीं सताते। ग्रहों के दुष्प्रभाव और राजभय से भी मुक्त रहता है। इसका जपने वाला, इसका श्रवण करने वाला नकारात्मकता से भी मुक्त रहता है। ऐसे व्यक्ति पर यदि कोई आपदा कभी आ भी जाए, कभी कोई भय उसको सताने लगे, तो इसका नियमित पाठ करने से
वो भय और आपदा से भी मुक्त हो जाता है। कहने का अर्थ ये कि इस सहस्त्रनाम स्रोत का पाठ प्रत्येक साधक को करना चाहिए, विशेषकर उनको जो भगवान शिव, माता शक्ति या भैरवनाथ की उपासना करते हैं। उनके लिए तो ये एक रामबाण पाठ है, श्री बटुक भैरव सहस्त्रनाम, जिसको हमने लिया है श्री रुद्रयामल तंत्र से। अब श्री भैरवनाथ जी के बहुत सारे स्तोत्र हैं, बहुत सारे श्लोक हैं, बहुत सारे मंत्र हैं, बहुत सारे प्रयोग हैं। आप कहेंगे तो धीरे धीरे वो भी आपके समक्ष प्रस्तुत कर